ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 16 श्लोका 1। दक्षः विरिञ्चितनयः अथ। दक्षः विरिञ्चितनयः अथ। दक्षो विरिञ्चितनयोऽथ। दक्षो विरिञ्चितनयोऽथ मनोः तनूजाम्। मनोः तनूजाम् मनोस्तनूजाम् मनोस्तनूजाम्। दक्षो विरिञ्चितनयोऽथ मनोस्तनूजाम्। दक्षो विरिञ्चितनयोऽथ मनोस्तनूजाम्। लब्ध्वा लब्ध्वा प्रसूतिम् इह प्रसूतिम् इह प्रसूतिमिह प्रसूतिमिह षोडश षोडश च आपकन्याः च आपकन्याः षोडश च आपकन्याः षोडश चापकन्याः षोडश चापकन्याः। लब्ध्वा प्रसूतिमिह लब्ध्वा प्रसूतिमिह षोडश चापकन्याः षोडश चापकन्याः। लब्ध्वा प्रसूतिमिह षोडश चापकन्याः लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। दक्षो विरिञ्चितनयोऽथ मनोस्तनूजाम्। लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। दक्षो विरिञ्चितनयोऽथ मनोस्तनूजाम्। लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे धर्मे त्रयोदश ददौ त्रयोदश ददौ धर्मे त्रयोदश ददौ धर्मे त्रयोदश ददौ। पितृषु स्वधां च पितृषु स्वधां च। धर्मे त्रयोदश ददौ पितृषु स्वधां च धर्मे त्रयोदश ददौ पितृषु स्वधां च। स्वाहां स्वाहां हविर्भुजि हविर्भुजि स्वाहां हविर्भुजि स्वाहां हविर्भुजि। सतीं गिरिशे सतीं गिरिशे त्वत् अंशे त्वत् अंशे त्वदंशे त्वदंशे। स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। दक्षो विरिञ्चितनयोऽथ मनोस्तनूजाम्। लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। दक्षो विरिञ्चितनयोऽथ मनोस्तनूजाम्। लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। दक्षो विरिञ्चितनयोऽथ मनोस्तनूजाम्। लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। दक्षो विरिञ्चितनयोऽथ मनोस्तनूजाम्। लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे।